देशे अद्य 47 स्थानेषु वृत्तिमेलकानां जायेत समायोजनम्। प्रधानमन्त्री नरेन्द्र मोदी 1 लक्षतः अपि अधिकेभ्यः नवनियुक्तेभ्यः युवकेभ्यः प्रदद्यात् नियुक्तिपत्राणि। कर्मयोगी भवनस्य संरचनागतं प्रथमचरणमपि अद्य स्थापितं भवेत्। बिहारराज्ये अद्य नीतीशप्रशासनस्य भवेत् प्रशासनसङ्घटनार्थं सामर्थ्यपरीक्षणम्। सहैव तत्र विधानसभाध्यक्षम् अवधबिहारी चौधरी इत्येतं विरुध्य आनीतः स्यात् अविश्वासप्रस्तावः। महाराष्ट्र विधानसभाध्यक्षस्य राहुल नार्वेकर इत्यस्य निर्णयं विरुध्य अद्य उच्चतमन्यायालये भवेत् वादश्रवणम्। शिन्दे सम्बद्धं दलगतं समूहमेव वास्तविकं शिवसेनादलम् इत्यस्य अवगमनविरुद्धमस्ति उद्धव ठाकरे इत्यस्य याचिका। साम्प्रतं श्रीलंका मॉरिशस देशयोः आरब्धा भवेत् UPI इत्याख्या धनान्तरणादिसेवा। देशद्वयस्य राष्ट्राध्यक्षौ सम्मिल्य प्रधानमन्त्री मोदी सेवायाः एतस्याः कुर्यात् आधिकारिकम् आरम्भम्। मॉरिशस देशे तु रूपे कार्ड इत्यस्यापि सेवाः क्रियन्ते। अद्य प्रभृति एव समारब्धाः। भाजपा दलाध्यक्षः JP नड्डा इत्यसौ अद्य उत्तरप्रदेशस्य मुजफ्फरनगरात् आरभेत ग्रामपरिक्रमा यात्राम्। मार्चमासस्य 12 दिनाङ्कं यावत् प्रायः 2 लक्षाधिकग्रामेषु सभानुष्ठानैः कृषकैः सह संवादः साधयिष्यते। अथ भारतस्य उदीयमानः टेनिस् क्रीडकः सुमित नागल इत्यसौ विजितवान् चेन्नई ओपन इत्याख्यां प्रतियोगिताम्। अन्तिमे निर्णायके च द्वन्द्वे तेन पराजितः इटली देशस्य क्रीडकः। अभिवादे अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्यश्रव्यमाध्यमेन नवनियुक्तेभ्यः 1 लक्षाधिकेभ्यः युवकेभ्यः नाम अभ्यर्थिभ्यः नियुक्तिपत्राणि वितरेत्। एतस्मिन्नेव अवसरे प्रधानमन्त्री नवदिल्ल्याम् एकीकृतपरिसरस्य कर्मयोगी भवनम् इत्यस्य प्रथमचरणस्य आधारशिलामपि स्थापयेत्। एषः परिसरः मिशन कर्मयोगी इत्यस्य विभिन्नेषु भागेषु परस्परं सहयोगं संवर्धयेत्। वृत्तिमेलकं तावत् देशे 47 स्थानेषु आयोज्यते। वृत्तिमेलकम् एतत् देशे मुख्यतया वृत्तिसर्जनाय प्रधानमन्त्रिणः प्रतिबद्धतां पूर्णां कर्तुं किञ्चन प्रकल्परूपमस्ति इति अवधातव्यम्। भारतीय जनता पार्टी इति दलं समग्रदेशस्य कृषकाणां मनोगतविषयान् ज्ञातुमस्ति सन्नद्धम्। एतदर्थम् अद्य प्रभृति ग्रामपरिक्रमा यात्रा समारब्धा भवेत्। एतस्याः यात्रायाः शुभारम्भः गोः हलस्य ट्रैक्टर इत्यस्य च पूजनेन भवेत्। भाजपा दलाध्यक्षः JP नड्डा एतस्य शुभारम्भं कुर्यात्। एतस्याः यात्रायाः अन्तर्गतं देशस्य प्रायः 2 लक्षग्रामेषु सभाः कृत्वा कृषकाणां मनोगतान् विषयान् ज्ञातुं प्रयासः करिष्यते। तेषां समस्याः आकाङ्क्षाः च ज्ञातुं तत्र कार्याचरणं भवेत्। अनन्तरं च कृषकैः प्राप्ताभिः सूचनाः भाजपादलस्य सङ्कल्पपत्रे सम्मिलिताः भवेयुः। भाजपादलस्य आग्रहः अस्ति यत् एतेन कृषकाणां मनोगतं सङ्कल्पपत्रे स्थानमवाप्नुयात्। एतस्याः यात्रायाः तावत् उद्देश्यं कृषकाणाम् आर्थिकक्षमतायाः संवर्धनम् अथ क्षेत्रानुसारं कृषकेभ्यः योग्यनीतीनां निर्माणमस्ति। महाराष्ट्र विधानसभाध्यक्षस्य राहुल नार्वेकर इत्यस्य निर्णयं विरुध्य अद्य उच्चतमन्यायालये वादश्रवणं भवेत्। शिन्दे सम्बद्धं दलगतं समूहमेव वास्तविकं शिवसेनादलम् इत्यस्य अवगमनविरुद्धं तावत् उद्धव ठाकरे याचिकां विहितवान् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः मध्यप्रदेशस्य झाबुआ स्थले प्रायः 300,700 कोटि व्यययुतानां निर्मास्यमानानाम् अनेकासां विकासपरियोजनानां समारम्भं कृतवान्। यत्र झाबुआवासिभ्यः जनजातीयसमुदायेभ्यः अपि अनेकाः योजनाः समाहिताः। युगपदेव प्रधानमन्त्री आहारानुदानयोजनायाः अन्तर्गतं प्रायः 2 लक्ष महिला लाभार्थिभ्यः आहारानुदानस्य मासिकदेयराशिमपि वितरितवान्। एतस्याः योजनायाः अन्तर्गतं मध्यप्रदेशस्य विभिन्नाभ्यः विशेषवञ्चितजनजातीयमहिलाभ्यः पौष्टिकाहारं प्रापयितुं प्रतिमासं 1500 रूप्यकाणि प्रदास्यन्ते। अत्रान्तरे प्रधानमन्त्री स्वामित्वयोजनायाः लाभार्थिभ्यः भूयोपि 1.5 लक्षसङ्ख्याकान् अधिकाराभिलेखान् वितरिष्यति।
तावत् नरेन्द्रमोदी प्रधानमंत्री आदर्श ग्राम योजना इत्येतस्याः अन्तर्गतं ग्रामाणां विकासार्थमपि निर्धारितं सहायता राशिं प्रदत्तवान्। प्रधानमंत्री झाबुआ स्थले एव सीएम राइड स्कूल इति विद्यालयस्य शिलान्यासं समाचरितवान्। अथ जलापूर्तिव्यवस्थाम् उद्दिश्य तलवाड़ा परियोजनायाः अथ रेलस्थात्रस्य पुनर्विकासाय आधारशिलाम् अपि स्थापितवान्। प्रधानमंत्री मध्यप्रदेशे अनेकाः मार्गविकासपरियोजनाः समेत्य अन्येषां विद्युत्स्थात्रपराणां विकासोपक्रमाणाम् अपि लोकार्पणं शिलान्यासं च समाचरितवान्। प्रधानमंत्री नरेन्द्र मोदी मध्यप्रदेशस्य झाबुआ स्थलीये यात्राक्रमे ह्यः विशाल वनवासी महाकुम्भं सम्बोधितवान्। समारोहस्थले तत्र उपस्थितः विशालः जनसमूहः प्रधानमन्त्रिणः मोदिनः सर्वात्मना स्वागतं कृतवान्। प्रधानमन्त्रिणा तावत् प्रत्युत्तरे अभिवादनं विज्ञाप्य सर्वेभ्यः कृतज्ञता प्रकटिता। प्रधानमंत्री नरेन्द्र मोदी स्वामी दयानंद सरस्वत्याः 200तमीं जन्मजयन्तीम् आलक्ष्य ह्यः आयोजितं समारोहं सम्बोधितवान्। गुजरातराज्यस्य मोरबी क्षेत्रे स्वामीवर्यस्य जन्मस्थले टङ्करे एष समारोहः अनुष्ठितः अभवत्। आभासीयमाध्यमेन कार्यक्रमं सम्बोधयता प्रधानमन्त्रिणा निरूपितं यत् तदीये जीवने स्वामी दयानंद सरस्वती वर्यस्य विशिष्टः प्रभावः अस्ति। तेन एतदपि उक्तं यत् स्वामी दयानंद सरस्वती वर्यः न केवलः वैदिकर्षिः प्रत्युत राष्ट्रचेतनायाः अपि ऋषिः आसीत्। प्रधानमंत्री उक्तवान् यत् भारतस्य विषये स्वामीवर्यः विश्वासं धारयति स्म। तमेव विश्वासम् आश्रित्य अमृतकालक्रमे अस्माभिः आत्मविश्वासे परिवर्धनं कर्तव्यमिति। प्रधानमंत्री महिलाधिकारिभ्यः महर्षि दयानन्दवर्यस्य कर्तव्यजातं सन्देशं च स्मृतवान्, सर्वान् च स्मरितवान् अपि। महर्षि दयानंद ने अपने दौर में महिलाओं के अधिकारों और उनकी भागीदारी की बात की थी। नई नीतियों के जरिए, ईमानदार कोशिशों के जरिए देश आज अपनी बेटियों को आगे बढ़ा रहा है। कुछ महीने पहले ही देश ने नारी शक्ति वंदन अधिनियम पास करके लोकसभा और विधानसभा में महिला आरक्षण सुनिश्चित किया है। देश के इन प्रयासों से जन जन को जोड़ना, ये आज महर्षि को सच्ची श्रद्धांजलि होगी। उत्तराखण्डस्य हल्द्वानी नगरे जातायाः हिंसायाः मुख्यारोपी अब्दुल मलिक इत्यसौ ह्यः उत्तराखण्डारक्षिदलेन दिल्ल्यां निगृहीतः। उत्तराखण्डारक्षिदलम् अब्दुल मलिक इत्येतं दिल्लीतः हल्द्वानीं नीतवत्, यत्र सः हिंसाविषये परिपृच्छ्यते। हल्द्वानीनगरे हिंसायाम् अब्दुल मलिकस्य भूमिका वस्तुतः अतीव महत्त्वपूर्णा इति कथ्यते। हल्द्वानी नगरे हिंसायाः अनन्तरम् आरक्षिबलेन महती सफलता प्राप्ता अस्ति। नैनीतालारक्षिदलम् उपद्रवे विशेषतः लग्नान् 5 जनान् निगृहीतवत्। एते उपद्रवे रताः जनाः सङ्गृहीतछायाचित्रादिसाक्ष्याणाम् आधारेण निगृहीताः सन्ति। एतन्मध्ये बनभूलपुराक्षेत्रं विहाय अन्येभ्यः क्षेत्रेभ्यः जनसमूहार्थं निषेधाज्ञा हृता अस्ति। जनपदप्रशासनं दुग्धं, भोजनसामग्रीम्, औषधादीनि अन्यानि आवश्यकवस्तूनि हि जनेभ्यः प्रापयति। अन्येषाम् अभियुक्तानां निग्रहणार्थम् आरक्षिदलीयाः समूहाः निर्मिताः सन्ति। जनसमूहनिषेधाज्ञा प्रभावितक्षेत्रं विहाय अन्येषु क्षेत्रेषु तावत् अन्तर्जालादिसेवा पुनः सञ्चारिता अस्ति। अयोध्याधाम्नि भगवतः श्रीरामस्य विग्रहं वीक्षितुम् उत्तरप्रदेशस्य विधानपरिषदोः सदस्याः ह्यः अयोध्यां सम्प्राप्तवन्तः। अयोध्यायां प्राप्तानाम् उत्तरप्रदेशस्य मन्त्रिणां, विधायकानां च उपरि जनाः पुष्पवृष्टिमपि कृतवन्तः। अत्र समाजवादीदलं विहाय सर्वेषां दलानां विधायकाः समाविष्टाः आसन्। सर्वैः च सदस्यैः जय श्रीराम इत्येवम् उद्घोषः विहितः। एते हि सदस्याः वस्तुतः उत्तरप्रदेशस्य मुख्यमन्त्रिणः योगिनः आदित्यनाथस्य अथ च विधानसभाध्यक्षस्य सतीश महाना इत्यस्य च निमन्त्रणम् अवाप्य भगवतः रामस्य विग्रहं द्रष्टुम् आगताः आसन्। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः पुणे स्थिते वेदश्री तपोवनमठे अध्यात्मगुरुं गोविन्ददेवगिरिवर्यं सम्मिल्य संवादं साधितवान्।
उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः तत्र गीताभक्त्यमृतमहोत्सवे अपि सहभागं कृतवान्। सः अवदत् यत् भक्तिजन्या हि शक्तिः शत्रुजनान् सर्वदैव निर्बलान् करोति इति। उत्तराखण्ड प्रशासनेन समान नागरिक संहिता विधेयक सम्बद्धः विधिः निर्मितः अस्ति। एतस्य च विधेः सफलतया क्रियान्वयनाय नियमावलीं सज्जीकर्तुं प्रारूपसमितिः संरचिता अस्ति। तत्र समान नागरिक संहिता विधेयकाधिनियमस्य सफलतया प्रभाविरूपेण वा क्रियान्वयनाय नियमावलीं सज्जीकर्तुं संरचितायां प्रारूपसमित्याम् उत्तराखण्ड प्रशासनेन पूर्वमुख्यसचिवस्य शत्रुघ्नसिंहस्य अध्यक्षतायां नवसदस्यीयः गणः संघटितः अस्ति। येषु 4 पदेन सदस्याः अपि सन्ति। समितिः एषा समान नागरिक संहितायां प्रस्तावितानां प्रावधानानां सुगमतया प्रवर्तनाय तथ्यानि समाविष्टानि कुर्यात्। उत्तराखण्ड प्रशासनं विधेयकस्य अभ्युपगमनानन्तरं प्रदेशे शीघ्रातिशीघ्रमेतं विधिं प्रवर्तयितुं कामयते। ध्यानयोग्यमस्ति यत् समान नागरिक संहिता विधेयकम् उत्तराखण्ड विधानसभायां पारितं गतं विधेयकं तावत् राजभवनमाध्यमेन राष्ट्रपतेः अनुमोदनार्थं प्रेषयिष्यते। प्रज्ञाप्रवाहस्य राष्ट्रीय संयोजकः जे नन्दकुमारः उक्तवान् यत् संस्कृतं मृतभाषा इति कथनमात्रम् उपहासास्पदमस्ति। अथ एतस्य पृष्ठे सनातनसंस्कृतेः विखण्डनार्थं योजनाबद्धः प्रयासः इत्येव वक्तुं शक्यते। एतस्याः दुःस्थितेः उत्तरदायित्वं देशस्य प्रथमप्रधानमन्त्रिणे जवाहरलाल नेहरू इत्येतस्मै एव। सः आरोपितवान् यत् संस्कृतविरोधी ननु सः अपि आसीदेव। सः वदति यत् भारतीया सनातनसंस्कृतिः कदापि अन्यस्य देशस्य समाजस्य जातेः वा विरोधं न कृतवती, किन्तु भारतस्य सनातनसंस्कृतेः हिन्दुत्वस्य च नाशाय सर्वैः अपि बहवः प्रयासाः कृताः इति नूनं दुःखास्पदम्। जवाहरलाल नेहरू विश्वविद्यालये पुस्तकस्य एकस्य विमोचनकार्यक्रमे सः एवं वदनासीत्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।